राष्ट्रसेवनकार्यमेतत् देवपूजनकार्यमेव। भारताय हि कार्यकरणं नित्यजीवनभागभूतम्। अयि राष्ट्रसेवकाः संस्कृतिभ्यां समर्पितजीवनाः भाषाप्रेमिणः च प्रियाः वार्तावलीदर्शकाः। एषः अहं गवीश द्विवेदी इह उपस्थितान् भवतः सर्वान् अपि दर्शकान् अभिवादये। अहं लता वशिष्ठा अपि वार्तावल्याः वैविध्ययुते एतस्मिन् अभिनवे अंके सर्वेषां सुहृदां दर्शकानां स्वागतं करोमि। दर्शकाः, यथा भवन्तः जानन्ति, वार्तावली दृश्यश्रव्यवाहिनीषु प्रसार्यमाणः एकमात्रं साप्ताहिकः संस्कृतकार्यक्रमः अस्ति। एतस्मिन् हि क्रमे भवतां ज्ञानवर्धनपुरस्सरं मनोरञ्जनाय प्रयतामहे वयम्। सत्यं, क्रमेऽस्मिन् सर्वादौ ज्ञानवर्धनपरम् एतदङ्कीयं सुभाषितम् आस्वादयामः। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। मन की प्रसन्नता, सौम्य भाव, मननशीलता, स्वयं पर नियंत्रण तथा भावों की सर्वथा शुद्धि, ये मन संबंधी तप कहे गए हैं। Serenity of mind, good-heartedness, silence, self-control, purity of nature, these things are called mental austerity. मनः सम्बद्धानि तपांसि अभिज्ञाय अधुना वार्ताहराणां तपः अपि अवलोकयामः। सत्यं, तादृशं वार्ताहरतपः यत् हि समाचार्य जगति घटिताः विविधक्षेत्रीयाः घटनाः संकलय्य वार्ताहराः उपस्थापयन्ति। संसरणशीले एतस्मिन् संसारे प्रतिक्षणं किमपि सुघटितं दुर्घटितं वा भवति। वस्तुतः ताभ्यः वार्ताभ्यः एव अतिप्रमुखाः वार्ताः चित्वा अत्र प्रदर्शयामः वयं प्रवाहमय स्वरेण। आयान्तु दर्शकाः, अवलोकयामः विगतसाप्ताहिकीः प्रमुखाः वार्ताः प्रवाहि वार्ता प्रभागे। राष्ट्रपति पदासीना द्रौपदी मुर्मुः नवदिल्ली स्थिते मेजर ध्यानचंद क्रीडाङ्गणे फेब्रुवरी मासस्य 18 दिनाङ्कं यावत् आयोज्यमानम् आदिमहोत्सवम् उद्घाटितवती। जनजातिगते समृद्ध विविधता परे आदिमहोत्सवे अत्र हस्तशिल्प प्राकृतिकोत्पाद व्यञ्जनादि सम्बद्धानि प्रायः 300 हट्टकानि प्रदर्श्यमानानि। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य भूयोपि 80+ जनपदेषु स्थितेषु स्थलेषु आयोज्यमानं विकसित भारत विकसित गुजरात इति कार्यक्रमं दृश्यश्रव्यतन्त्र प्रणालिकया सम्बोधितवान्। अत्रान्तरे गुजराते प्रधानमन्त्री आवास योजनायाः अन्यावास योजनानां च अन्तर्गतं निर्मितानां गृहाणाम् उद्घाटनं भूमिपूजनं च समाचरितवान् प्रधानमन्त्री। प्रधानमन्त्री नरेन्द्र मोदी ईटी नाउ ग्लोबल बिजनेस समिट इत्याख्यं वाणिज्यगतं शिखर सम्मेलनं सम्बोधितवान्। अत्रान्तरे तेन विगते दशके प्राप्ताः देशस्य उपलब्धयः वर्णिताः। प्रधानमन्त्री कथितवान् यत् एषः सः समयः यदा देशः शताब्दीनां कृते आत्मानं सुदृढं करोति। मोदी प्रशासनेन देशस्य कल्याणम् उद्दिश्य भूतपूर्व योगदानं कृतवद्भ्यः प्रसिद्धेभ्यः पूर्व प्रधानमन्त्रिणे चौधरी चरण सिंहाय, पीवी नरसिम्हा राव इत्येतस्मै अथ देशे हरितक्रान्तेः जनकाय कृषि वैज्ञानिकाय डॉक्टर एम.एस. स्वामीनाथन वर्याय देशस्य भारतरत्न इति सर्वोच्च नागरिक सम्मान प्रदानपरा घोषणा कृता। ऐषमः वित्तसङ्कल्प सत्रावधौ सदनद्वये अनेकानि महत्वपूर्णानि विधेयकानि अभ्युपगतानि। तावत् वित्तसत्र समापनात् पूर्वं राममन्दिरम् अथ तत्र जातं प्राणप्रतिष्ठा कार्यक्रमम् आधृत्य अनुष्ठिते चर्चाक्रमे लोकसभायां वरिष्ठः भाजपादलीयः सदस्यः सत्यपाल सिंहः स्वविचारान् उपस्थापितवान्। उत्तराखण्ड विधानसभायां समान नागरिक संहिता विधेयकं ध्वनिमतेन पारितं गतम्। एतेन सममेव उत्तराखण्डं समान नागरिक विधि प्रवर्तकं देशस्य प्रथमं राज्यं संवृत्तम्। विधेयकम् अधिकृत्य चर्चाक्रमे प्रत्युत्तरन् मुख्यमन्त्री पुष्कर सिंहः धामी एतद् विधेयकं महिलानां सुरक्षा शक्तीकरणार्थं च अत्यन्तं महत्वपूर्णं प्रतिपादितवान्। देशस्य नवोदय विद्यालयेषु अध्ययनरतेभ्यः प्रतिभाशालि छात्रेभ्यः उच्चशिक्षा प्रदाने आर्थिक सहायताम् उद्दिश्य केन्द्रीय शिक्षा मन्त्री धर्मेन्द्र प्रधानः विद्याञ्जलि स्कॉलरशिप प्रोग्राम इत्येतस्य छात्रवृत्तिपरकस्य वेबफलकस्य समारम्भं कृतवान्।
भारतीय रिजर्व बैंक इत्येतेन अनुक्रमं षष्ठवारं कथमपि परिवर्तनं विनैव निक्षेपमितिः 6.5% स्थापिता अस्ति। अग्रिमवित्तवर्षाय वास्तविक सकल गृहोत्पाद वृद्धि प्रतिशतता तावत् 7% एव भवेत् इत्यपि भारतीय रिजर्व बैंक इत्येतेन अनुमितम् अस्ति। रशिया देशीया इग्ना बारादोष नामधेया काश्यां सिद्धिदात्री दीक्षां स्व्यकरोत्। काश्यां शिवाला स्थितस्य वाग्योग चेतना पीठाध्यक्षस्य आशापति शास्त्रिणः अध्यक्षतायाम् एषः दीक्षा कार्यक्रमः सम्पन्नः, यत्र इग्ना इत्येषा नूतनं नाम गोत्रं च प्राप्तवती। प्रवाहः जीवनस्य किञ्चन अनिवार्यम् अङ्गं भवति। यदि जीवने प्रवाहः न स्यात् तर्हि आनन्दस्य अनुभूतिरपि न स्यात्। सत्यं। प्रवाहेन सह सुख दुःखयोः कर्तव्याकर्तव्ययोः समञ्जनमपि भवति अपेक्षितम्। तदेव कृतवन्तः महापुरुषाः, अथ तन्मार्गम् एव अनुसरन्तः सन्ति सत्पुरुषाः अधुनापि। एतादृशमेव सत्पुरुषमालक्ष्य वृत्तविशेषम् अत्र अवलोकयामः। स्वामी भक्ति सिद्धांत सरस्वती ठाकुर प्रभुपादः भक्ति वेदांत संप्रदायस्य प्रतिष्ठितः आचार्यः, आध्यात्मिक गुरुः, भक्ति प्रचारकश्च, यस्य जीवनं समर्पितमासीत् श्रीकृष्ण भक्ति द्वारा लोक कल्याणाय। अनतिचिरम् एव एतस्य सार्धैकशततमी जयन्ती आमानितं गता, यत्र प्रधानमन्त्री नरेन्द्र मोदी भक्ति सिद्धांत स्वामिनं नमस्कृत्य भक्ति साधनायाः संकीर्तने सहभागं कृतवान्। चैतन्य महाप्रभोः शिष्य परंपरायां लब्ध जन्मनः भक्ति सिद्धांत सरस्वती वर्यस्य जीवनम् आध्यात्मिक चेतनायुतम् आसीत्। गौड़ीय मठ संस्थापकः एषः श्रीकृष्ण भक्त्या जीवने आनंद प्राप्ति मार्गं लोकं दर्शितवान्। अथ भक्ति सिद्धांत सरस्वती वर्यं स्मरन् प्रधानमंत्री तदीयं जीवनं ज्ञान भक्ति मार्गयोः संतुलन रूपं प्रतिपादितवान्। चैतन्य महाप्रभु जैसी दैवीय विभूतियां समय के अनुसार किसी न किसी रूप से अपने कार्यों को आगे बढ़ाती रहती है। श्रील भक्ति सिद्धांत प्रभुपाद उन्हीं के संकल्पों की प्रतिमूर्ति थे। साधना से सिद्धि तक कैसे पहुंचा जाता है, अर्थ से परमार्थ तक की यात्रा कैसे होती है, श्री शील भक्ति सिद्धांत जी के जीवन में हमें पग पग पर ये देखने को मिलता है। अत्रावसरे प्रधानमंत्री आध्यात्मिक गुरोः सम्मानने स्मारक प्रैषचिटिकाम् अथ नाणकं च प्रवर्तितवान्। बुद्ध्या कुशाग्रः एषः स्वामी द लिविंग एन्साइक्लोपीडिया इति नाम्ना अपि आसीत् प्रकीर्तितः। एतस्य एव शिष्यः अभयचरणारविन्दः भक्ति वेदांत स्वामी प्रभुपादः अनन्तरम् इस्कॉन इत्यनया संस्थया विदेशेषु भक्ति मार्गं प्रसारितवान्। वस्तुतः तादृशे समये यदा लोकः विविधैः वैज्ञानिकाविष्कारैः संयुतः सन् उन्मत्तः आसीत्, तदा विश्वाय भक्ति मार्गं प्रदर्श्य लोकहितं साधितवान्। He was the first one जिन्होंने अपने शिष्यों को वेस्ट में भेजा प्रचार करने के लिए। ऐसे नहीं सिर्फ एक आध कोई स्पीच देकर कोई वापस आ गया, ना ना ना, वहां रहे, वहां के लोगों को भक्त बनाने का प्रयास करने का जो पहला इनिशिएटिव था, दैट वाज बाय श्रील भक्ति सिद्धांत सरस्वती ठाकुर प्रभुपाद जी। और फिर उन्हीं के ही वन ऑफ द बेस्ट डिसाइपल्स, हिज डिवाइन ग्रेस अभय चरणारविंद भक्ति वेदांत स्वामी श्रील प्रभुपाद, जब वो अमेरिका गए, सो उसका परिणाम है इस्कॉन। और आज इस्कॉन के माध्यम से पूरी दुनिया भर में सनातन धर्म का प्रचार हो रहा है। यस, पर वो किनके शिष्य हैं? वेल, उनके शिष्य हैं जिनकी 150th बर्थ एनिवर्सरी, डिवाइन अपीयरेंस एनिवर्सरी है। साधनातः सिद्धिं यावत् अर्थतः परमार्थ प्राप्तिं यावत् पथ प्रदर्शकः एषः आचार्यः, तदीया शिष्य परंपरा च चिरं लोकहितं कुर्वती वैष्णव संप्रदायस्य आध्यात्मिक रिक्ततायाः विश्वे संरक्षणं नूनं कुर्यात्। वार्तावली वृत्तं डीडी न्यूज़।
महापुरुषाणाम् एतेषां जीवनं सर्वदा सर्वथा च अनुसरणयोग्यं भवति। ऋषिरूपाः इमे भारताय सततं सेवमानाः राष्ट्रसम्पत्तिरूपाः एव। आम्, तस्मात् एतादृशानां वरेण्यानां कार्यपद्धतिः चिरम् अनुपालनीया सर्वैरपि। दर्शकाः, वार्तावल्याम् अधुना क्रमः अस्ति तृतीयप्रभागस्य। तृतीयप्रभागे च अद्य प्रदर्शयितुम् अस्ति अयोध्याधाम्नि प्राणप्रतिष्ठा समारोहावधौ अन्तर्जालमाध्यमेन दृश्याङ्कितः संवादविशेषः। दर्शकाः, विश्वस्मिन् विशेषरूपेण च भारते वयसा नैव कर्मणा आचरणेन च व्यक्तेः महत्ता भवति। आम्, संवादे एतस्मिन् एतादृशी एव अल्पवयस्का परं प्रतिष्ठिता संस्कृतशास्त्रीय स्तोत्रगायिका सूर्यगायत्री नामधेया आसीत् उपस्थिता। सूर्यगायत्री, तावत् अहं तु प्रथमतः वार्तावल्यां भवत्याः स्वागतं करोमि। नमो नमः। नमस्ते, थैंक यू। प्रथमतः अहं ज्ञातुकामः यत् सङ्गीतक्षेत्रे नाम भवदीया या यात्रा अस्ति सा कथम् आरब्धा? नाम बाल्यकालात् आरब्धा, परन्तु तत्र रुचिः केन वर्धिता, अथवा कुलदीप एम् पै इत्येतेन सह कथं योगः जातः? So, about my musical journey, I started learning at my age of 5. So my father was a mridangam artist, and my family itself was a music family. So I got inspired naturally from my family itself. And learning, I started under Sri Nishant sir, my father's friend. And after that, I got to know Kuldeep Etan. So he's also my father's friend. They were all in connection from last when I was too young. So I had to sing this Hanuman Chalisa for the recording. So I went for that. And after that, we started, Kuldeep Etan started his Vande Guru Paramparam series with Ganesh Pancharatnam. Most of you have heard that. So it was my first YouTube release. So I'm very thankful to Kuldeep Etan because this was my turning point in my musical journey. And I started with Ganesha Pancharatnam. And after that, Hanuman Chalisa, Aigiri Nandini, Bhagyada Lakshmi, so many releases came. And yeah, he was doing all my recordings, and he turned my musical journey into another level. So I'm always sincere to him. And after that, I started learning at under one more guru. It's Anandi teacher. She's from Calicut. So I'm also from Calicut. So I'm learning under regular music classes under Nishant Etan and Anandi teacher. वस्तुतः अहं यथा जानामि, अन्ये अपि दर्शकाः यथा जानन्ति संस्कृतस्य, यत् भवत्याः गीतानि, स्तोत्राणि वस्तुतः बहु प्रसिद्धानि सन्ति, यथा ऐगिरि नन्दिनी अस्ति अथवा वन्दे मातरम् अस्ति। तर्हि अहं ज्ञातुकामः यत् कथमिव संस्कृतेन सह भवती संयुक्ता जाता, यत् भवती एवम् एव गीतानि तत्र चिनोति, अथवा संस्कृतस्य शुद्धम् उच्चारणं कथं कर्तुं पारयति इति। About Sanskrit, I always clear with some knowledgeable person who is a Pandit in Sanskrit or some Swamijis here. So the meaning and everything I'll check. But I don't know how to speak Sanskrit, but I always try to understand the meaning of the sloka which I'm singing or recording. So in school, I had Sanskrit as a subject. So I have that connection only with Sanskrit. But I always try to clear about the pronunciations and meanings, which is very specific in the particular Sanskrit language. And I consider Sanskrit as a very divine language. So I always try to understand the meaning of every stotras I sing, and I clear the pronunciations with somebody who is very knowledgeable about that. साम्प्रतं सकलः अपि देशः श्रीराममयः जातः अस्ति। अचिरादेव प्रधानमन्त्री नरेन्द्र मोदी अपि भवत्याः यद् गीतमस्ति श्रीरामसम्बद्धं भजनं तद् अन्तर्जाले तत्र नाम प्रसारितवान् अस्ति। वस्तुतः कथम् अनुभवः जायमानः अस्ति? I felt very, very happy and blessed at that time because at the special and specific month of Prana Pratishtha, so I never expected that my Ram Bhajan, like I sang this for Kuldeep Etan's channel.
So it was in Vande Guru Paramparam series. So I was very young at that time. So at this time, after 7 years, I didn't expect that that particular bhajan will turn out like this. And my special thanks to our Honorable Prime Minister Narendra Modi ji for sharing this at this special month of Prana Pratishta. And my sincere thanks to Kuldeep Edna also, who did this, who gave this to the world. सम्यक् अपि श्रावयितुमर्हति अस्मान् अपि यत् कं तत्र किं गीतं वस्तुतः अस्ति तत् श्रीरामचन्द्र कृपालु भज मन हरण भव भयदारुणम् नव कंज लोचन कंज मुख कर कंज पद कंजारुणम् श्रीरामचन्द्र कृपालु भज मन हरण भव भयदारुणम् श्रीराम श्रीराम बहु मधुरं सुमधुरम् एतत् अपि अन्यत् गीतमपि श्रावयितुम् अर्हति यथा मन्ये अन्ये दर्शकाः अपि नाम श्रोतुकामाः भवेयुः ठुमक चलत रामचन्द्र ठुमक चलत रामचन्द्र बाजत पैजनिया ठुमक चलत रामचन्द्र बाजत पैजनिया ठुमक चलत रामचन्द्र बहु सम्यक् वस्तुतः भवती शास्त्रीयसङ्गीतमाश्रित्य गायति परन्तु अधुना यः समाजः अस्ति वस्तुतः सः आधुनिकसङ्गीते निमग्नः दरीदृश्यते कथमिव संयोजयति कथमिव आकर्षयति तान् जनान् भवति So I'm learning pure Carnatic music from last 10 years. But I think for the youngsters of this world or the main the people of youth, we need to come on a lighter way of singing for influencing them. And I always try to sing very common bhajans also at my performances. I'll get so many requests also, which is popular in YouTube also. So I always try to balance both, like the pure Carnatic version and also the devotional lighter version of the music for mainly youngsters, because we all need the next generation to be in this culture and the spirituality and to support our Sanatana Dharma. So we need all of the youngsters to lead the next generation properly. So I always try to balance both. अध्यात्मेन सह अथ सांस्कृतिकरिक्थैः सह भवदीयं समग्रमपि गीतप्रस्तुत्यादिकं भवति नाम सङ्गीतप्रस्तुत्यादिकं तद्भवति तर्हि अत्र विशेषकारणं किमस्ति कथमिव तत्र आत्मनः संयोजनं करोति भवति I think our spirituality and devotion helps in music very, it has a very crucial role in sing the songs soulfully and devotion with devotion. So we need a lot of dedication and devotion to pursue this music at the extreme level. So especially for Carnatic and classical music, we need the bhakti and the soul in the song mainly. So the spirituality and our Sanatana Dharma will help us to lead a very for life also. It has a crucial role playing in our daily life and also in music, also mainly in Carnatic music. So I always believe that our chanting, our mantras, our Sanatana Dharma will help us to lead a very good musical journey. मम अन्तिमः प्रश्नः यत् सङ्गीतगीतप्रस्तुत्यादि सन्दर्भे भवदीयाः काः सन्ति अग्रिमाः परियोजनाः अथ कैः सह संयुक्ता भवति कथमिव गीतसङ्गीतादिकं सर्वं प्रस्तुयात् I'm doing so many Rama bhajans as upcoming projects, and I also did Rama chanting mantra, which has released on 22nd January.
Hmm. on the time of Prana Pratishta. We all got that chanting mantra of Sri Ram Jai Ram Jai Jai Ram. So I have released that Active. one, so you can go Mhm. hear that. Mhm. And Krishna Bhajan also released. So it's in my Surya Gayatri YouTube channel, so you can all check it out. Oh, And more songs are coming on different languages, more in Sanskrit, the stotras, everything. बहु सम्यक्। सूर्यगायत्री, भवती वस्तुतः नाम संस्कृतसङ्गीतप्रतिमूर्तिः इव साम्प्रतं राजते। नाम अग्रिमम् अपि यत्किमपि जीवनम् अस्ति गीतसङ्गीतादिसम्बद्धं भावत्कं तद् एवमेव उन्नतिशिखरं प्रति गच्छेत् इति अहं शुभं कामये भवत्यै। तावत् भवत्या अस्मदर्थं वार्तावल्यै समयः कल्पितः, एतदर्थं बहुशः धन्यवादाः सन्तु। नमस्ते। Namaste. अत्यन्तम् उत्कृष्टः संवादः तथैव च उत्कृष्टमस्ति तदीय गानम्। गानतपसः प्रभावः अत्रापि दृष्टः। क्रमेऽस्मिन् अग्रेसरामः अथ प्रदर्शयामः गानक्रमं सङ्गीतनिर्झर्याम्। मनोमोदकरं संगीतं। दर्शकाः संगीतं तादृशम् औषधमस्ति येन सकलरोगाः दूरी भवन्ति। तत्रापि संस्कृतगानं शास्त्रीयगानं वा अन्यतमं भवति। प्रियप्रेक्षकाः, एतादृशानि ज्ञानसङ्गीतयुतानि स्तोत्राणि तत्र भवतां समेषां समक्षम् उपस्थापयितुं प्रयतामहे वयम्। अधुना कालः अस्ति अङ्कसमाप्तेः, परं ततः पूर्वम् अत्रोल्लिखितेषु सङ्केतस्थलेषु स्वप्रतिक्रियाः अवश्यं लिखन्तु। यतः भवतां प्रतिक्रियाः अस्माकम् उत्साहवर्धनाय परिष्काराय च उपयोगिन्यः भवन्ति। प्रतिक्रियालेखनतत्पराः सन्तः तत्र भवन्तः अधुना अस्मान् अनुज्ञापयन्तु अग्रिमाङ्कसिद्धतायै। मङ्गलं भूयात्, शुभं शिवं च भूयात्। नमो नमः। स्वभक्ताग्रगण्ये कपीशे महिषे अणिकैर्
सुचैतन्यमेतद्वदन्यं न मन्ये यतो भूतमेयं वियत्पायुतेजो ज्वलरादिकार्यं चरं चाचरं च। जय श्री राम।